इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललित मोहनः तिवारी। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य गुजराते विधानसभा निर्वाचनाय भाजपेति दलस्य प्रचाराभियानस्य प्रारम्भः करिष्यते। निर्वाचनायोगेन उत्तरप्रदेशस्य मैनपुरी निर्वाचनक्षेत्रे ओडिशा, राजस्थान, बिहार, उत्तरप्रदेश, छत्तीसगढ़ अथ च इत्येतभ्यः क्षेत्रेभ्यः उपनिर्वाचनाय विधानसभा उपनिर्वाचनानां घोषणा कृता। सप्त विधानसभा निर्वाचन क्षेत्रेषु उपनिर्वाचनाय मतगणना अद्य भविष्यति। यूएनएफसीसीसी इत्येतत् सम्बद्धं कॉप 27 इत्येतस्य दलानां सम्मेलनस्य 27वें सत्रम् अद्य इजिप्ट नगरस्य शर्म अल शेख इत्यस्मिन् स्थाने भविष्यति। अपि च क्रीडा वार्तासु, आईसीसी 20-20 विश्व चषक क्रिकेट प्रतिस्पर्धायां अद्य मेलबर्न क्रीडांगणे भारत जिम्बाब्वे दलयोर्मध्ये प्रतिस्पर्धा भविष्यति। इदानीं वार्ता विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य गुजराते विधानसभा निर्वाचनाय भाजपेति दलस्य प्रचाराभियानस्य प्रारम्भ करिष्यते। श्रीमोदी अद्य दक्षिण गुजरातस्य कपराड़ा क्षेत्रे एकां जनसभामपि सम्बोधयिष्यति। एतदनन्तरं प्रधानमन्त्री भावनगरे एकस्मिन् सामूहिक विवाह समारोहे भागं ग्रहीष्यति। अस्माकं वार्ताहर समुदीरितवान् यत् राज्य विधानसभा निर्वाचनस्य घोषणानन्तरं प्रधानमन्त्रिण नरेन्द्रमोदिन इयं प्रथमा गुजरात यात्रा भविष्यति। हिमाचलप्रदेशे निर्वाचन प्रचाराभियानं प्रवर्तते। अस्मिन् निर्वाचने प्रथमचरणाय मतदानम् अस्य मासस्य 12 दिनांके भविष्यति। दिसम्बर मासस्य 8 दिनांके मतगणना भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी एकदिवसीय यात्रायै हिमाचलप्रदेशं सम्प्राप्तः गतदिवसे। तत्र श्रीमोदी सुन्दरनगरे एकां जनसभाम् अपि सम्बोधितवान्। असौ प्रोक्तवान् यत् मतदानमिदं हिमाचलप्रदेशस्य अग्रिम 25 वर्षेभ्य निर्णायकत्वेन भविष्यति। सममेव सः प्रोक्तवान् यत् अस्मिन् प्रदेशे पुनरेकवारं स्थिरप्रशासनस्य आवश्यकता वर्तते। अस्य कृते जनाः पुनरेकवारं भारतीय जनता पार्टीति दलाय मतदानं कुर्युः। प्रधानमन्त्री नरेन्द्रमोदी कांग्रेसदलं कट्वालोचयन् प्रोक्तं चेत् स्वतन्त्रताया अनन्तरं कांग्रेसदलेन हिमाचलप्रदेशे विकासकार्याणि नैव विहितानि सन्ति। गुजरातप्रदेशे प्रथमचरणीय विधानसभा निर्वाचनाय नामांकन प्रपूरणस्य तिथयः निर्वाचनायोगेन घोषिताः। प्राथम्येन 89 विधानसभा क्षेत्रेषु मतदानं भविष्यति। एतानि क्षेत्राणि दक्षिण गुजरातेन सह कच्छ सौराष्ट्रादिषु सन्ति। अस्य मासस्य 14 दिनांकतः प्रत्याशिनः प्रथमचरणीय मतदानाय नामांकनं पूरयितुं शक्यन्ते। तदनुसारमेव राजनीतिक गतिविधय सजवं राज्ये प्रवर्तन्ते। निर्वाचन आयोगः उत्तरप्रदेशस्य मैनपुरी निर्वाचन क्षेत्रे ओडिशा, राजस्थान, बिहार, उत्तरप्रदेश, छत्तीसगढ़ लोकसभानां उपनिर्वाचनाय विधानसभा उपनिर्वाचनानां घोषणा कृता। ओडिशाया पदमपुरे, राजस्थानस्य सरदारनगरे, बिहारस्य कुरहनी क्षेत्रे, छत्तीसगढ़स्य भानुप्रतापपुरे अथ उत्तरप्रदेशे रामपुरे अग्रिम मासस्य 5 दिनांके मैनपुरी संसदि क्षेत्रेण साकं उपनिर्वाचनानि भविष्यन्ति। अवधेयं वर्तते यत् समाजवादी पार्टीति दलस्य मुलायम सिंह यादवस्य निधनानन्तरं मैनपुरी लोकसभा स्थानं रिक्तं जातम्। मतगणना दिसम्बर मासस्य 8 दिनांके भविष्यति। एतत् सम्बद्धा सूचना अस्य मासस्य 10 दिनांके प्रसारयिष्यते। सप्त विधानसभा निर्वाचन क्षेत्रेषु उपनिर्वाचनाय मतगणना अद्य भविष्यति। एतेषु निर्वाचन क्षेत्रेषु महाराष्ट्रस्य अंधेरी पूर्वे, बिहारस्य मोकामा गोपालगंज क्षेत्रयोः, हरियाणायाः आदमपुरे, तेलंगाना राज्यस्य मुनुगोडे, उत्तरप्रदेशस्य गोला गोकर्णनाथे, ओडिशायाः धामनगरे गुरुवासरे मतदानानि संजातानि सन्ति। यूएनएफसीसीसी इत्येतत् सम्बद्धं कॉप 27 इत्येतस्य दलानां सम्मेलनस्य 27वें सत्रम् अद्य इजिप्ट नगरस्य शर्म अल शेख इत्यस्मिन् स्थाने भविष्यति। सम्मेलनमिदं अद्यारभ्य 18 दिनांकं यावत् आयोजयिष्यते। इति वार्ताः।